नारद उवाच भोगणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भा गजवक्त्रतिलोचनाः मुक्तिदसुभदश्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दनस्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहं। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव या प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गिरीष्टक ज्ञानश्रेष्ठं परिष्टस्य तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षि तत्रैवान्तर्धते विभुः नारदः प्रेयौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे सङ्कल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनीं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरे पदम् इति श्री नारदपञ्चरात्रे ज्ञानामृतसारे प्रथमैकरात्रे गणपतिस्तोत्रं नाम सप्तमोऽध्यायः समाप्तः।